राम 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 राम। श्रीमद् वाल्मीकि रामायण सुंदरकांड पारायणम 65th sargam. Here the Hanuman is giving the ornament called Sudamani is giving. This is all are requested to pray for yourself and your family and the universe. Panchashashtimadar sargah Chudamani pradanam तदह प्रश्रवणं शैलं ते गत्वा चित्रकाननं प्रणम्य शिरसा रामं लक्ष्मणं च महाबलं युवराजं पुरस्कृत्य सुग्रीवमभिलाध्य च प्रवर्तिमदसीतायाः प्रवग्धुमवष्पाक्रभो रावणान्दपुरे रोदं राक्षसी पिच्छदर्जनं रामे समनुरागं च यच्चायं समयः कृतः एतदाज्ञान्ति ते सर्वे हरयो रामसन्निधौ। वैदेहीमक्षतां श्रुत्वा रामस्तूध्रमब्रवीत् क्व सीता वर्धते देवी कथं च मयि वर्धते एतन्मे सर्वमाख्यान वैदेहीं प्रतिवानराः। रामस्य गदितं श्रुत्वा हरयो रामसन्निधौ शोधयन्ति हनुमन्तं सीतावृद्धान्तगोविदम्। श्रद्धाध्यादे वसनं तेषां हनुमान् मारुदात्मजः प्रणम्य शिरसा देव्यैः सीतायै दां दिशां प्रतिः उवाच वाग्यं वाग्यं च सीताया दर्शनं यथा। समुद्रं लङ्घयित्वाहं सदयो जनमायतम् अगच्छं जानकीं सीतां मार्गमानो दिदृक्षयः। यक्षसूडामणिः श्रीमान् मया सुपरिरक्षितः मनसीलायास्तिलको कण्डपार्श्वे निवेशितः। तत्र लङ्केति नगरी रावणस्य दुरात्मनाः दक्षिणस्य समुद्रस्य तीरे वसति दक्षिणे। तत्र तिष्ठा मया सीता रावणान्तपुरे सति सन्यस्य द्वै जीवन्ति रामा राममनोरथम्। तृष्टा मे राक्षसी मध्ये दर्ज्यमाना मुहुर्मुहुः राक्षसीभिर्विरूपापि रक्षिता प्रमतावने। दुःखमापथ्यते देवी तथा अदुघोषिता सती रावणान्द अपुरे रावणान्दः पुरे रुद्धा राक्षसीभिः सुरक्षिता एकवेणिधराधीना द्वयी चिन्तापरायणा। अदशय्या विवर्णाङ्गी पद्मिनीव हिमावगे रावणाद्विनिवृद्धार्धा मर्धव्यकृतनिश्चया देवी कदञ्चित् कागुस्त ध्वत्मना मार्गिता मया। इक्ष्वाकुवंशविज्ञातिं चनैकीर्तयता गग सा मया नरशार्दूला विश्वासमुपदादिता। ददः सम्पाषिता देवी सर्वमर्दं च दर्शिताः रामशुक्रीवसख्यं च श्रुत्वा प्रतिमुपाकता। नियतः समुताचारो भक्तिशास्यास्तद्वयि एवं मया महापागा तृष्टा जनकनन्दिनी उग्रेण धवसा युग्धा द्वद्भग्यपुरुषर्षभः अभिज्ञानं च मे दत्तं यदा वृद्धं दवान्तिके। चित्रकूटे महाप्राज्ञ वायसं प्रतिराघवः। विज्ञाप्यः नरव्याघ्रो रामो वायुसुतद्वयाः। अखिलेनः यत्पृष्ठमिति मामाह जानकीः अयं चास्मै प्रताधव्य यन्नात्सुपरिरक्षितः ब्रुवता वसनान्येलं सुग्रीवस्योपशृण्वतः। एष सूढामणिः श्रीमान् मया सुपरिरक्षितः मनशियालायास्थितोः कण्डपार्श्वे निवेशितः त्वया प्रणष्टे तिलके तं किल स्मर्धुमर्हसि एष निर्यातितः श्रीमान् मया ते वारिसम्भवः। एतं दृष्ट्वाः प्रमोदिष्ये व्यसेने ध्वमिलादग जीवितं तारयिष्यामि मासं दशरथात्मजः। ऊर्ध्वं मासन्नझीलेयं रक्षसां वसमागता इति मामब्रवीतु सीता कृशाङ्गी धर्मचारिणी रावणान्तपुरे रुद्धा मृगिवोत्फुल्ललोचना। एतदेव मया आख्यातं सर्वं राघवयध्यताः सर्वदा सागरजरे सन्तराः प्रविधीयतम्। दौजादाज्वशौ राजपुत्रो विनिध्वा तदा पिञ्चनं राघवाय प्रदाय देव्या साख्यातं सर्वमेवानुपूर्व्यात् वाचा सम्पूर्णं वायुपुत्रः चशंसः। इति श्रीमद् रामायणे सुन्दरकाण्डे पञ्चषष्टितमः सर्गः। Thus in this Srimad Valmiki Ramayanam, the sage Valmiki, in this Sundarakanda Parayanam in 65th Sargam, clearly explaining about the Hanuman giving the ornament called Chudamani. Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram. Jai Bol Anjaneya Swami ki Jai.